हरिः ओम् श्री गुरुभ्यो नमः। भगवद्गीता त्रयोदशोऽध्यायः श्लोकम् 35। क्षेत्रक्षेत्रज्ञयोरेवम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च भूत प्रकृति मोक्षं च ये विधुर्यान्ति ते परम् ये विधुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विधुर्यान्ति ते परम् भूत प्रकृति मोक्षं च ये विधुर्यान्ति ते परम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विधुर्यान्ति ते परम्